గణేశాయ శ్రీ గురుభ్యో నమః. ఈరోజు మనం ఆదిత్య హృదయం చదువుకుందామండి. తదో యుద్ధ పరిశ్రాంతం సమరే చింతయా స్థితం రావణం జాగ్రతో దృష్ట్యా యుద్ధాయ సముపస్థితం దైవతైస్స సమాగమ్య ద్రష్టుమభ్యాగతోరణం ఉపగమ్య బ్రవీద్ రామ మగస్యో భగవాన్ ఋషిః. రామ రామ మహాబాహో శృణుగుహ్యం సనాతనం येन सर्वनरीन् वत्स समरे विजयिष्यसि. आदित्य हृदयं पुण्यं सर्वशत्रुविनाशनं जयापहं जपे नित्यमक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनमायुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मनो हेश तेजस्वी रश्मिभावना एष देवासुरगणान् लोकान् पातिगवस्थिभिः एष ब्रह्मश्च विष्णुश्च शिवस्कन्दप्रजापतिः महेन्द्रोदनतः कालो यमः सोमो ह्यपां पतिः पितरो वसवस्साज्य हस्विनो मरुतो मनुः वायुर्वह्निप्रजाप्राणा प्रणकर्ता प्रभाकरः आदित्यसविता सूर्य खगपोषा गभस्तिमान् सुवर्णसदृशो भानु स्वर्णरेता दिवाकरः हरिदस्वसहस्राक्षी सप्तशक्ति मरीचिमान् तिमिरोर्मदनस्सम्भु स्पष्टा मार्ताण्डां सुमान् हिरण्यगर्भ शिशिरस्तवनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खशिशिरनाशनः व्योमनादस्तमो भेदी रुग्यजुस्सामपारगः घनवृष्टिरपामित्रो विन्ध्यवीधिप्लवङ्गमः आतपी मण्डली मृत्यु पिङ्गळः सर्वतापनः रविर्विश्वो महातेज रक्तसर्वोद्भवोद्भवः नक्षत्रकरः ताराणामभितो मदिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मनमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमे गिरये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांसो आदित्याय नमो नमः नमः उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मे सनाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमग्नाय शत्रुघ्नाय मितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वह्नये विश्वकर्मणे नमस्तमोभिविघ्नाय रवये विलोकसाक्षिणे नाशयत्येष वैभूतं तथैव सृजति प्रभुः पायत्येष तवत्येष वर्षत्येष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठिता एष चैवाग्निहोत्रञ्च फलं चैवाग्निहोत्रिणां वेदाश्चक्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः एवमापस्तु कृष्येषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन्नावसीदति राघवः पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिम् एतद्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वदिष्यसि एवमुक्त्वा तदागस्त्यो जगाम च यदागतम् एतच्छ्रुत्वा महातेज नष्टशोको भवत्तथा धारयामास सुप्रीतो राघव प्रयतात्मवान् आदित्यं प्रेक्ष्य जप्त्वा तु परं हर्षमवाप्तवान् त्रिराचम्य शुचिर्भूत्वा धनुराधाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागतं सर्वयत्नेन महता वधे तस्य धृतो भवेत् अधरविरवद निर्नीक्ष्य रामं मुदितमनः परमं प्रहृष्यमाणः निशचरपति संक्षयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति श्री आदित्यहृदयं सम्पूर्णम्.